मनसां प्रजवेषु असमा बहु। मनसां प्रजवः, मनसो वेगः नाम किं? मनसः सामर्थ्यं, बुद्धिसामर्थ्यं, मेधाशक्ति। तत्र असमाः बहु, सर्वे अक्षिमन्तः कर्णवन्तः, तत् सर्वं समानता दृश्यते, किन्तु बुद्धिसामर्थ्ये असमाः दृष्टाः। कस्यचित् उन्नतं सामर्थ्यं, कस्यचित् मध्यमं सामर्थ्यं, कस्यचित् सामान्यं सामर्थ्यम्, एवं सामर्थ्ये भिन्नाः भिन्नाः दृष्टाः। तत् कथयति आस्य दद्नाः अपरे, उपकक्षदद्नाः अपरे। तर्हि ह्रदाः, केचित् ह्रदाः केचित् आस्यदद्नाः, आस्यपर्यन्त आस्यपरिमाणक जलयुक्ताः, एतावत् पर्यन्तं जलम्। एतत् अस्ति खलु परिमाणवचने एवमस्ति खलु, दद्न मात्र परिमाणे दद्नच द्वयसच दद्न मात्रचः, द्वयसच दद्न परिमाणार्थ था। अत्र जानु दद्नं जलम् अस्ति नाम जानुपर्यन्तक जलम् अस्ति इत्यर्थः। अत्र कटि दद्नं जलम् अस्ति नाम कटिपरिमाणक जलम् अस्ति, कटिपर्यन्तम् आगच्छति जलम्। एवमत्र ह्रदाः इत्यस्ति खलु मन्त्रे, तदर्थं कथयन् अस्ति ह्रदाः आस्यदद्नाः, आस्यपर्यन्तक जलयुक्ताः। उपकक्षदद्नाः अपरे, केचित् ह्रदाः कक्षसमीपपर्यन्तक जलयुक्ताः। कक्षं नाम अयं भागः, तत्पर्यन्तक जलयुक्ताः। एतावत् पर्यन्तं जलम्, एतावत् पर्यन्तं जलम्। प्रसङ्गतः तत् शब्दम् आस्यम् इति शब्दं वदति। आस्यं नाम साधारणतया मुखम् इत्यर्थः। मुखमपि मौत् फेस् इति अर्थद्वये प्रयुज्यते। अत्र मौत् इत्यर्थे दर्शयति। आस्यं नाम किम्? अस्यते, आस्यम् अस्यते, असुक्षेपे इति धातुरस्ति खलु। असुक्षेपे इति धातोः निष्पन्नः आस्य शब्दः इति वक्तव्यम्। अर्थात् अन्नादिग्रासः अत्र क्षिप्यते खलु असुक्षेपे, तस्मात् इदम् आस्यम्। आस्यम् असुक्षेपे इति धातोः निष्पन्नं पदम् इति मन्तव्यम्। अथवा आस्यन्दते एतत् अन्नम् इति वा, अथवा एतत् अन्नम् आस्यन्दते, अन्नं द्रवीकरोति। यत्किञ्चित् अन्नं द्रवीकृत्य ददाति खलु देहं प्रति, जठरं प्रति। यत्किञ्चित् अन्नम् आस्ये गच्छति चेत् तदा आस्ये तस्य चर्वणप्रक्रियायां तद् द्रवीभवनं। तस्मात् एतत् अन्नं खाद्यपदार्थं द्रवीकरोति। तस्मात् कारणात् वा तद् आस्यम् इति, आस्यन्दते। तर्हि दध्नं नाम किम्? अत्र दध्नच् प्रत्ययः प्रायः तत्काले प्रसिद्धः न स्यात्। दध्नं पदमेव स्वीकरोति, प्रत्ययं न स्वीकृतवान् खलु। दध्नं प्रायः यास्कस्य काले पदत्वेन अस्य ग्रहणम् आसीत्। दध्नं दध्यते स्रवति कर्मणः।
दध स्रावे इति धातुरस्ति, दध स्रावे। तर्हि दध्नं दध्यते दध धातुतः निष्पन्नम् इति वक्तव्यं। दध्नम् इति पदं स्रवति कर्मणः। स्रवति नाम किम्? निस्सरति, गच्छति, प्रवहति। स्रवति। स्रवत्यर्थकस्य अतः स्रावार्थकस्य दध् धातोः निष्पन्नः दध्नम् इति शब्दः। दस्यते वा स्यात्, तत् दसु हिंसायाम् इति धातुरस्ति खलु, दस्यति। तदेव दस्यवः इति उच्यते खलु, दस्युः। तस्मात् धातुतः वा दध्नम् इति पदम् आगतम् इति वक्तव्यम्। विदस्ततरं भवति, विदस्ततरं भवति। विदस्ततरं भवति नाम दुर्बलं, क्षीणं क्षीणं भवति। दधि यदस्ति क्षीणं क्षीणं भवति खलु अन्नं, यत्र अन्नं क्षीणं क्षीणं भवति, विदस्ततरं भवति। प्रस्नेयाः ह्रदाः इव एके प्रस्नेयाः ददृशिरे। प्रस्नेयाः नाम स्नानयोग्याः इत्यर्थः। प्रस्नेयाः स्नानयोग्याः। ह्रदाः इव एके केचित्। तर्हि पूर्णतया इत्थं मन्त्रार्थः द्रष्टव्यः। गुरुकुले सर्वे छात्राः बाह्याकारदृष्ट्या समानाः दृश्यन्ते। अक्षिवन्तः, अक्षण्वन्तः, कर्णवन्तः, सखायः समानाकाराः दृश्यन्ते। पादौ द्वौ, हस्तौ द्वौ, नेत्रद्वयं, कर्णद्वयम्, एकं मुखं, शिरः एकं, सर्वं समानतया दृश्यते। किन्तु गुरुः तत्र गुरुः पाठमपि समानतया करोति, शब्दश्रवणमपि समानतया सम्भवति इत्यर्थः। तथापि ज्ञानग्रहणे परस्परं भिन्नाः भवन्ति छात्राः, परस्परं भिद्यन्ते। कस्यचित् समीचीनं ग्रहणं, कस्यचित् मध्यमं ग्रहणं, कस्यचित् अल्पं ग्रहणम्, एवं भवति। एवं लोके वृष्ट्यादिकमपि समानतया पतति चेदपि एकस्मिन्नेव परिसरे, अत्रैव परिसरे समानतया वृष्टिपातादिकं भवति चेदपि कस्मिंश्चित् हृदे आस्यपर्यन्तं जलं, कस्मिंश्चित् हृदे कक्षपर्यन्तं जलं, कस्मिंश्चित् हृदे जानुपर्यन्तं जलम् इति जलसङ्ग्रहे भेदः भवति। जलसङ्ग्रहः तत्तत् हृदसामर्थ्यमाश्रित्य भवति। एवं सादृश्यम् अत्र वक्तुम् इच्छति। केचित् हृदाः स्नानयोग्याः दृष्टाः। प्रश्ने स्नात्वा, अत्र स्नात्वा उद्वे ददृश्रे इति मन्त्रे स्नात्वाः, स्नात्वाः हृदाः नाम स्नानयोग्याः इत्यर्थः। तदेव प्रश्नेयाः इति शब्देन ददृश्रे इति शब्दस्य ददृशिरे, ददृश्रे इति वैदिकप्रयोगः। ददृशिरे, ददृशे, ददृशाते, ददृशिरे। स्नानार्हाः, प्रस्नेयाः नाम कः अर्थः चेत् तथा स्नात्वाः नाम कः, स्नात्वा नाम त्वा प्रत्ययान्तशब्दः नास्ति, स्नात्वः, स्नात्वौ, स्नात्वाः इति शब्दः, अयं वैदिकशब्दः। ह्रदः इति शब्दः कस्मात् धातोरागतः इति जिज्ञासायामः। ह्रदो ह्रादते शब्दकर्मणः। ह्रदशब्दे इति धातुरस्ति। ह्रदशब्दे, ह्रदशब्दे इति धातोरागतः ह्रदः इति शब्दः।
ह्लादतेर्वा शीतीभावकर्मणः अथवा ह्लद शीतीभवने अर्थात शीतलीभवनार्थक ह्लद धातु तस्मात् वा ह्रदः आगतः इति मन्तव्यम्। युष्माभिः दृष्टं स्यात् प्रायः घर्मकाले पुष्करिण्याः जलम् अथवा कूपजलं शीतलं भवति। ह्रदः नाम साधारण पुष्करिणी नास्ति, सहजतया गर्तादिकं भवति खलु, तत्र जलं भवति खलु, गर्तवत् कूपवत् गर्तः भवति, जलं भवति, सः ह्रदः। तस्मिन् ह्रदे घर्मकाले शीतलं जलं भवति, कूपेऽपि तथा घर्मकाले शीतलं जलं, शीतकाले घर्मजलम् अनुभूयते। दृष्टमस्ति वा एतत् युष्माभिः? कूपे तत् घर्मकाले शीतली भवति इति द्रष्टव्यमिति दुर्गाचार्यादिभिः उक्तम्। शीतीभावकर्मणः इत्युक्तवान् खलु, तदा शीतीभाव घर्मकाले शीतली भवति, सत्यमस्ति। शीतलं जलं, कूपजलं नाम बहु कोल्ड् भवति, फ्रिड्ज् जलवत् भवति। तर्हि ह्रदशब्दः उभयथापि व्युत्पादयितुं शक्यः इत्यर्थः। अथापि समुच्चयार्थे भवति। अपि च त्वत् इति पदं समुच्चयार्थे भवति। पर्याया इव त्वदाश्विनम्। कः मन्त्रः मूलं किम् इति न ज्ञायते, अत्र अर्थः यः लिखितः स एव द्रष्टव्यमस्ति। पर्यायाः आश्विनञ्च पर्यायाश्च इति वस्तुतः अत्र अन्वयः। आश्विनञ्च पर्यायञ्च, अश्विनी देवता सम्बन्धम् आश्विनं भवति। आश्विनञ्च पर्यायाश्च इति चकारार्थः अत्र चार्थः अस्ति। त्वत् इत्यस्य चार्थः अथ ये प्रवृत्ते अर्थे अमिताक्षरेषु ग्रन्थेषु वाक्यपूर्णा आगच्छन्ति पदपूर्णास्ते मिताक्षरेषु अनर्थकाः। अमिताक्षरेषु ग्रन्थेषु नाम ज्ञायते वा? गद्यभागेषु इत्यर्थः। गद्यभागः वेदे कुत्र अस्ति? यजुर्वेदे अस्ति। यजुर्वेदः गद्यरूपः। तत्र वाक्यमेव भवति, तत्र पादः नास्ति, चतुर् छन्दः नास्ति। छन्दः अस्ति चेत् पादनियमः आगच्छति, तत्र वाक्यम्। तदेव अथ ये प्रवृत्ते अर्थे अमिताक्षरेषु ग्रन्थेषु वाक्यपूर्णाः। अर्थे पूरिते सति अमिताक्षरेषु ग्रन्थेषु नाम वाक्यात्मकेषु ग्रन्थेषु यजुर्वेदे। तो तत्र अक्षरस्य मितिः नास्ति। छन्दोबद्धे मन्त्रे किं भवति? अक्षरस्य परिमितिर्भवति खलु। अस्मिन् छन्दसि तावन्ते वर्णा अक्षराणि स्युः इति नियमः भवति, किन्तु अत्र तथा नास्ति। गद्ये तथा नास्ति। अक्षराणि
अनियतानि भवन्ति, नियताक्षराणि अत्र न भवन्ति। तस्मात् कथयति अमिताक्षरेषु ग्रन्थेषु केचित् वाक्यपूरणाः शब्दाः आगच्छन्ति। तत्र वाक्यपूरकत्वं द्रष्टव्यम्। यतोहि वाक्यमात्रं तत् न पद्यं। पद्यं चेत् पादः आगच्छति। ते मिताक्षरेषु पदपूरणाः भवन्ति। सत्यमेव। ते यदि छन्दोबद्धेषु मन्त्रेषु तिष्ठन्ति तर्हि पादपूरणा इति भवन्ति। मिताक्षरेषु नाम छन्दोबद्धेषु मन्त्रेषु ग्रन्थेषु, छन्दोबद्धेषु ग्रन्थेषु पदपूरणा। किमर्थम् इति चेत् अनर्थकाः। पदं पूरयति, वाक्यं पूरयति नाम अनर्थकः। तस्य अर्थः नास्ति। अनर्थकाः तर्हि ते शब्दाः के? कम्, ईम्, इत्, उ। चत्वारः शब्दाः प्रदत्ताः। कम्, ईम्, इत्, उ। इदानीं कम् इत्यस्य अनर्थकप्रयोगं दर्शयति। कम् इत्यस्य अनर्थकप्रयोगः निष्त्वक्त्रासश्चिदिन्नरो भूरितोकाभृकादिव बिभ्यस्यन्तो ववाशिरे शिशिरं जीवनायकम्। निष्त्वक्त्रासः चिदिन्नर भूरितोकावृकादिव बिभ्यस्यन्तो ववाशिरे शिशिरं जीवनायकम्। कम् इति प्रयोगः अन्ते अस्ति। यानी मन्त्रार्थः कः इति पश्यामः। केचन अत्र न नरौ नरः इति शब्दः अस्ति। नराः नरौ नरः इति नास्ति, न नरौ नरः इति शब्दः अस्ति, किन्तु नृशब्दः एकः, सः शब्दः अस्ति। अत्र नरः निष्त्वक्त्रासः अर्थात् आच्छादनवस्त्ररहिताः। शीतकाले भीतस्य कस्यचित् दरिद्रपुरुषस्य वर्णना अस्मिन् मन्त्रे अस्ति। शीतकाले भीतः दरिद्रः जनः, तस्य अवस्था वर्णिता अस्ति। निष्त्वक्त्रासः आच्छादनवस्त्ररहिताः भूरितोकाः। भूरितोका तोकं नाम अपत्यम्। अपत्यं तोकम् इत्यमरकोशे अर्थात् पुत्रः पुत्र्यः। तर्हि अनेक पुत्रपुत्रीयुक्ताः अनेकापत्ययुक्ताः निष्त्वक्त्रासः। वस्त्राणि स्वल्पानि सन्ति, अपत्यानि अनेकानि सन्ति। ते उरुकादिव बिभ्यस्यन्तः ववाशिरे। उरुकादिव, उरुकः नाम ज्ञायते। उरुकः व्याघ्रप्रभेदः। व्याघ्रप्रभेदः चिन्तितं न ज्ञायते। उरुकः सर्वदा एव सः बुभुक्षितः भवति इति उच्यते। उरुकोदरः इति भीमस्य नामधेयम् अस्ति खलु, तत्र कारणं तथैव। भीमः सर्वदा एव बुभुक्षितः, तत् प्राणिवत्। उरुकः अपि सर्वदा बुभुक्षितः, सर्वदा अन्यप्राणिनं सः खादितुमेव इच्छति, बुभुक्षाकारणं।
भीमस्यापि तथैव सर्वदा भोजने च उल्का बिभ्यस्यन्तः नाम बिभ्यतः भयम् अनुभवन्तः बिभ्यस्यन्तः ववाशिरे नाम आक्रन्दनं कृतवन्तः हेमन्तकाले हिमपातः जायते ततः भीतः हेमन्तः इत्यस्य नामकरणस्य मूलं हिमपातः हिमपातः भवति चेत् डेञ्जर् हिमप्रदेशः अस्माकं नास्ति इति कारणात् न ज्ञायते हिमप्रदेशे तत् ज्ञायते हिमपातः भवति चेत् बहु डेञ्जर् हेमन्त ऋतौ किं जातं दरिद्राणाम् एवम् अवस्था जाता निष्वक्त्रासः वस्त्ररहिताः भूरितोकाः अधिक अपत्ययुक्ताः ऊर्काः नरः जनाः ऊर्कादिव बिभ्यस्यन्तः ववाशिरे व्याघ्रादिव भीताः हेमन्तात् भीताः ववाशिरे नाम आक्रन्दनं कृतवन्तः शिशिरं जीवनाय अस्माकं जीवनं कर्तुं शिशिर ऋतुः भवतु आगच्छतु शिशिर ऋतुकाले शीतस्य क्षयः भवति खलु तस्मात् अस्माकं जीवनाय शिशिरं भवतु तत्र अन्ते खम् इत्यस्ति कम् इत्यस्य कोऽपि अर्थः नास्ति इति ग्रन्थकारस्य आशयः जीवनाय शिशिरं भवतु इत्यर्थः कम् नाम अनर्थकपदप्रयोगः छन्दसः पूरणार्थं पदपूरणार्थं पादपूर्णाः इत्युक्त्वा कम् इत्यस्य पादपूर्णार्थे प्रयोगः शिशिरं जीवनाय इत्यस्ति मन्त्रे शिशिरं पदं कथमागतं शिशिरं शृणातेः शम्नातेर्वा द्वितीय धातुः न ज्ञातः श्रृ हिंसायाम् इति धातुरस्ति शृणाति तस्मात् धातुतः शिशिरम् आगतम् इति मन्तव्यम् तो शम्नातेर्वा अयं शम धातुः कः इति न शाम्यति इति वा हाँ तर हिंदी मध्ये शम मारना इति अर्थः प्रदत्तः श्रृ हिंसाय अथवा शम धातोः आगतः शिशिर शब्दः इति मन्तव्यम् इदानीं कम् इत्यस्य समाप्तं कम् इति तु समाप्तं कम् अनन्तरम् ईम् इत्यस्ति खलु कम् ईम् ईम् इत्यस्य अनर्थकप्रयोगः आमेनं सृजत हाँ एवं वस्तुतः आ ईम् एनं सृजत अत्र सन्धिकारणात्
अन्वये क्रियमाणे आ इत्यस्य क्रियापदेन सह अन्वये क्रियमाणे तर्हि एनम् आसृजत एनं नाम सोमम् इत्यर्थः प्रकृतः प्रसक्तिः सोमरसम् आसृजत निष्पादितवन्तः तर्हि ईम् इत्यस्ति खलु तस्य कः अर्थः इति चेत् कोऽपि अर्थः नास्ति अनर्थकः सः प्रयुज्यते केवलं पदपूरणः अथवा वाक्यपूरणः गद्यात्मकवेदभागे अस्ति चेत् वाक्यपूरणः पद्यात्मकवेदभागे अस्ति चेत् पदपूरणः आसृजत एनम् इदानीं प्रकरणं प्रदर्शयति एनम् आसृजत सुते सुते नाम सोमरसस्य निष्पादने कृते सति एनं देवेभ्यः अर्पयितुं सिद्धाः बभूवुः इत्यर्थः सोमरसः यदा सिद्धः जातः तदनन्तरं तत् अर्पयितुं सिद्धः भवति इदानीम् आम् ईम् इत् इत्यस्ति तमिद्वर्धन्तु नो गिरः नः गिरः तं वर्धयन्तु अस्माकं स्तुत्यात्मक वचनानि गिरः नाम सामान्यं वाक्यमत्र नास्ति स्तुत्यात्मक वचनं गिरः तं वर्धन्तु कथं वर्धन्तु इति चेत् आर्षप्रयोगः एव अयं वैदिकप्रयोगः वर्धयन्तु इत्यर्थे वर्धन्तु तर्हि तम् इत् तर्हि इति इत्यस्य कः अर्थः इति चेत् अत्र मन्त्रे इत् इति प्रयोगः केवलं पदपूरणः इत् इत्यस्य विशिष्टः कोऽपि अर्थः न भवति इति यास्कः कथयति तं वर्धयन्तु नो गिरः स्तुतयः तर्हि गिरः नाम स्तुतयः इत्यर्थः स्तुत्यात्मकाः मन्त्राः तं वर्धयन्तु प्रसङ्गतः गिर् इति शब्दस्य मूलं दर्शयति गिरो गृणाते गृ स्तुतौ धातुरस्ति गृणाति गिरो गृणाते गृस्तुतौ इति धातु स्तुत्यर्थक गृ धातुतः गीः गिरौ गिरः इति शब्दः निष्पन्नः तस्मात् अत्र गिरः इत्यस्य स्तुतिः इत्यर्थः इत् अनन्तरं किमस्ति उ अयमुते समदसि कपोत इव गर्भधिं प्रसिद्धमन्त्रः अयमुते समदसि कपोत इव गर्भधिं अयमुते समतसि अयम् उ ते इति पदच्छेदः अस्ति उ इत्यस्य प्रयोगः अत्र अस्ति समतसि नाम सम्पतसि सम्पतसि नाम उड्डयनं कृत्वा आगच्छसि इत्यर्थः तर्हि हे इन्द्र त्वं यज्ञे आह्वाने कृते सति शीघ्रम् आगच्छसि कपोत इव गर्भधिं स्वकीय वासस्थानं कपोतः
यथा पुनः पुनः गत्वा गच्छति तद्वत् भवानपि अस्माकं यागशालां प्रति गमनागमनं करोषि। एवम् अयं मन्त्रः अत्र अयमु इत्यस्ति। अयम् उ अयमु कोऽपि व्यत्यासः नास्ति। लौकिकसंस्कृतेऽपि ईदृशप्रयोगः अस्ति किं किमु इति। किमु अत्र वक्तव्यं किं किं किमु अर्थः समानः। उ इति अधिकं श्रूयते। उ इत्यस्य विशिष्टः कोऽपि अर्थः नास्ति। इदं तदु इत्यादि आगतं पूर्वमपि आगतम्। अनर्थकः अत्र अयं ते समतसि अयं तव सम्पातं करिष्यति इति पूर्वस्य वाक्यस्य वार्ता। इवोऽपि दृश्यते। इव इति प्रयोगः अपि अनर्थकः दृश्यते। सादृश्यार्थे इव इत्यस्य प्रयोगः अस्माभिः दृष्टः पूर्वम्। अनर्थकः अपि भवति अयं कदाचित्। सुविदुरिव सुविज्ञायेते इव। सुविदुरिव नाम सम्यक् जानन्ति इत्येव अर्थः। इव इत्यस्य कोऽपि अर्थः नास्ति। सुविज्ञायेते सुविज्ञायेते इव इत्यस्ति। इव इत्यस्य कोऽपि अर्थः नास्ति। सुविज्ञायेते सम्यक् अवगम्येते इत्येव अर्थः। अयं कः मन्त्रः प्रसङ्गः कः इति नैव जानन्ति। यास्कः तत्कालेन मन्त्रम् उद्धृतः। अथापि न इत्येषः इत्यनेन संप्रयुज्यते परिभये। न इत्येषः मन्त्रः प्रयुज्यते परिभये। न इत्यस्य इत्यनेन साकं प्रयोगः भवति परिभये। परिभयं नाम किं? भयं। भयं परिभयं नाम भयम् इत्येव भीतिः। भीत्यर्थे नेत् न प्लस् इत् नेत्। नेत् इति प्रयोगः भीत्यर्थे भवति। एतद् आश्चर्यकरमस्ति। नेत् भीत्यर्थे। देवाः सर्वदा वेद पक्षपातिनः। वेदमन्त्रोक्त कर्माचरणेन देवानां बलवर्धनं भवति। राक्षसाः तद्विरुद्धः। विरुद्धमेव कार्यं सर्वदा कृतवन्तः। किन्तु राक्षसानां पत्न्यः जानन्ति एतत् अस्माकं पतिभिः यत् कार्यं क्रियते एतत् पापकार्यम्, एतत् सम्यक् नास्ति। तस्मात् राक्षसपत्नीनाम् अयं भयोद्गारः। राक्षसपत्नीनां भयोद्गारः इति उच्यते। एतत् अन्य व्याख्याग्रन्थे प्रसङ्गः लिखितः अस्ति। दुर्गादिव्याख्याग्रन्थे राक्षसपत्नीनां भयोद्गारः। तर्हि भयोद्गारः कथमस्ति? हविर्भिरेके स्वरितः सचन्ते। एके नाम केचित्। राक्षसपत्नीनां वार्तालापः अस्ति। केचित् हविर्भिः स्वर सचन्ते। इतः स्वर सचन्ते। केचित् जनाः अस्मात् भूलोकात् हविर्भिः हवीरूपसाधनेन अर्थात् यज्ञाचरणेन यागकरणेन स्वर सचन्ते स्वर्गं प्राप्नुवन्ति। स्वर इत्यव्ययं स्वरव्ययं स्वर्गनाक इति उच्यते खलु घोषे। स्वर्गं प्राप्नुवन्ति। केचित् जनाः हविर्दानेन अर्थात् यज्ञाचरणेन स्वर्गं सचन्ते लभन्ते प्राप्नुवन्ति गच्छन्ति। सुन्वन्त एके सवनेषु सोमा। सवनेषु यज्ञेषु सोमान् सुन्वन्तः अर्थात् सोमेन हवनं कुर्वाणाः सोमरसेन
हवनं कुर्वाणाः सोमपानं च कुर्वाणाः स्वर् सचन्ते स्वर्गं प्राप्नुवन्ति। शचीर्मदन्तः अथवा केचित् शचीः मदन्तः। शचीः नाम शचीभिः इत्यर्थः। तृतीयार्थे द्वितीया प्रयोग। शचीभिः नाम स्तुत्यात्मकवचोभिः इत्यर्थः। स्तुत्यात्मकवचोभिः मदन्तः नाम आनन्दयन्तः देवान् सन्तोषयन्तः। स्तुत्यात्मकवचनैः देवान् सन्तोषयन्तः स्वर् सचन्ते स्वर्गं लभन्ते। उत केचित् एके दक्षिणाभिः दक्षिणादानं दत्वा दक्षिणादानेन एव यत् पुण्यं प्राप्तं तत् पुण्यबलेन स्वर् सचन्ते। नेत् अहो आश्चर्यम् इत्यादिकं यद् उच्यते तद्वत् नेत्। नेत् नाम भयं भवति। अस्माकं कृते तु भयं भवति। किमर्थं? जिह्मायन्त्यः नरकं पतामः। जिह्मायते नाम वक्री भवति, वक्राचरणं करोति, मिथ्याचरणं वक्राचरणं शास्त्रप्रतिषिद्धाचरणं कुर्वाणाः वयं नरकं पतामः, वयं नरकं गच्छामः। राक्षसैः किं कृतमस्ति? अत्र यद् वर्णितं तद् विरुद्धमेव। किं कृतं? हविर्भिरेके स्वरितः सचन्ते इति मन्त्रः। हविर्दानेन अर्थात् यज्ञाचरणेन यज्ञस्य ध्वंसकार्यं कृतवन्तः राक्षसः। सोमं सुन्वन्तः सोमरसेन हवनं कुर्वाणः इत्युक्तं। तादृशयागकार्यमपि ध्वस्तवन्तः राक्षसः। दक्षिणादानमपि यागे सम्भवति। तादृशयागमपि नाशितवन्तः राक्षसाः। तस्मात् राक्षसपत्नीनाम् आलोचना अस्ति, एवं जिह्मायन्त्यः अनाचरणं आचरणं कुर्वत्यः वयं नरकं पतामः, नरकं गच्छामः। नरकमेव अस्माकं। नेत् नाम भयं भवति, मरणानन्तरं नरकम्। तर्हि न इत्यस्य इत् इत्यनेन प्रयोगः भवति चेत् भयम् इत्यर्थः। अहो इति चेत् यथा आश्चर्यम् इति, एवं नेत् इति चेत् भयम् इत्यर्थः। नरकं नाम कः अर्थः? यत्र दुःखम् एव अस्ति। सुखम् अल्पमपि नास्ति। तत् लिखति नरकं निअरकम्। निअरकं नाम नीचैर्गमनम् इत्यर्थः। न अस्मिन् रमणं स्थानम् अल्पमप्यस्ति। रमणं स्थानं नाम रतिप्रदायकम् आनन्दप्रदायकं स्थानम् अल्पमपि नास्ति। नरकं नाम अरकं नाम गमनं, नरकं नाम न्यरकं, निअरकं। नीत्युपसर्गस्य का अर्थः अत्र? नीचैः, नीचैर्गमनम्, अधोगमनम्। किमर्थम् अधोगमनम् इत्युच्यते इति चेत् अधोगमनं सुख अभावदृष्ट्या। सुखदायकम् अल्पमपि स्थानं तत्र नास्ति। भूलोके दुःखमस्ति चेदपि सुखदायकस्थानमपि अस्ति। किन्तु नरकलोके
दुःखमात्रमस्ति, सुखदायकस्थानं किमपि नास्ति। न अस्मिन् रमणं स्थानं रतिकरं स्थानम् अल्पमप्यस्ति इति वा नरकम् इति पदम्। तादृशे नरके वयं पतामः।